ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधि साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि सद्गुरुं तं नमामि। ब्राह्मभक्तः देवः तस्य शक्तिः च एतयोः कोऽपि भेदः अस्ति वा? श्रीरामकृष्णः यदि पूर्णज्ञानं लभ्यते तर्हि तयोः भेदः नास्ति इति अनुभवः भवति। पूर्णज्ञानविहीनः एतम् अभेदानुभवं न प्राप्नोति। यावत्पर्यन्तम् अहं त्वम् इति भावना भवति यावत्पर्यन्तम् अहं प्रार्थनां करोमि अथवा ध्यानं करोमि इति भावना भवति तावत्पर्यन्तं त्वं भगवान् प्रार्थनां शृणोषि इति भावना अपि भवति। भगवान् एका व्यक्तिः इति बोधः भवति। त्वं प्रभुः, अहं दासः, त्वं पूर्णः, अहम् अंशः, त्वं माता, अहं शिशुः इति बोधः भवति। अहं पृथक्, त्वं पृथक् इति भेदबोधः भवत्येव। एषः भेदबोधः देवेन एव युष्मासु कारितः भवति। अतः एव पुरुषः महिला, प्रकाशः अंधकारः इत्यादीनां बोधः युष्मासु भवति। यावत्पर्यन्तं एषः भेदबोधः भवति तावत्पर्यन्तं साकारभगवान् अभ्युपगन्तव्यः एव। अस्मासु अहम् इत्येतत् देवेन एव स्थापितमस्ति। सुलभतया तस्य निर्गमनं न भवति। यावदवधि अहम् इत्येतद् भवति, भेदबुद्धिः भवति, तावदवधि सगुणब्रह्म अङ्गीकरणीयं भवति। सगुणब्रह्मणः व्यपदेशः एव कालः अथवा आद्याशक्तिः इति। विजयः आदिशक्त्याः दर्शनं प्राप्तुं किं करणीयम्? श्रीरामकृष्णः व्याकुलतया तां प्रार्थय, तस्याः कृते रोदनं कुरु, तदा चित्तशुद्धिः भवति। निर्मलजले सूर्यस्य प्रतिबिम्बं द्रष्टुं शक्यते। भक्तस्य अहम् इत्यस्मिन् दर्पणे सगुणब्रह्मणः इत्युक्ते आदिशक्त्याः दर्शनं लभ्यते। किन्तु दर्पणः भृशं सम्यक् मार्जनीयः। दर्पणे
मालिन्यमस्ति चेत् तस्मिन् सम्यक् न प्रतिबिम्ब्यते। यावदवधि अहम् इत्यस्मिन् जले सूर्यः द्रष्टव्यः भवति, सूर्यं द्रष्टुम् अन्यः मार्गः न भवति। यावदवधि प्रतिबिम्बितसूर्यादृते यथार्थसूर्यं द्रष्टुं कोऽपि उपायः नास्ति, तावदवधि शतप्रतिशतं सूर्यः एव सत्यः। सः प्रतिबिम्बितसूर्यः एव आदिशक्तिः। ब्रह्मज्ञानम् आवश्यकं चेत् तं प्रतिबिम्बितसूर्यम् अवलम्ब्य यथार्थसूर्यं प्रति गच्छ। अस्माकं प्रार्थनायाः श्रोतृभूतं तत् सगुणब्रह्म एव याचस्व, तदेव तुभ्यं ब्रह्मज्ञानं ददाति। यतः यत् सगुणब्रह्म तदेव निर्गुणब्रह्म, या शक्तिः सा एव ब्रह्म। पूर्णज्ञानलाभानन्तरं एषः अभिन्नतानुभवः भवति। भगवती ब्रह्मज्ञानं दातुं शक्नोति, किन्तु प्रायशः यथार्थभक्तस्य उत्कण्ठा ब्रह्मज्ञानार्थं न भवति। अन्यः एकः मार्गः अस्ति, सः ज्ञानयोगः। सः नितान्तं कठिनमार्गः। ब्राह्मसमाजेन सम्बद्धाः यूयं ज्ञानिनः न, यूयं भक्ताः एव। ये ज्ञानिनः तेषां विश्वासः ब्रह्मसत्यं, जगन्मिथ्या, अहं, त्वं, सर्वं स्वप्नवत् इति भवति। सः अन्तर्यामी, तस्मै सरलमनसा शुद्धमनसा प्रार्थनाम् अर्पय। सः त्वां सर्वम् आवेदयति। अहङ्कारं त्यक्त्वा तस्मिन् शरणागतः भवसि चेत् त्वया सर्वं लभ्यते।